ఓం శ్రీ గురుభ్యో నమ. హరి ఓం. గణానాన్వా గణపతిగం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः सीदसादनं श्रीमहागणाधिपतये नमः. प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रिजवतु श्रीमहासरस्वत्यै नमः. गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः. श्रीगुरुभ्यो नमः. हरि ओम. इषेत्वोर्जेत्वा वाजवस्थोपाजवस्थदेवो वस्सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमग्निया देव भागमूर्जस्वतीः पजस्वतीः प्रजावतीरनमेवा अयक्ष्मामावस्तेन ईशतमाघशगुंसो रुद्रस्य हेतिः परिवो वृणक्तु ध्रुवा अस्मिन् गोपतौ स्यादवह्वीर्यजमानस्य पशून् पाहि. ओम. यज्ञस्य घोषतसि प्रत्युष्टगुं रक्षः प्रत्युष्टा अरातयः प्रेयमगाद्धुषणा परिहिरच्छमनुना कृता स्वधजा वितष्टात आवहन्ति कवयः पुरस्ताद्देवेभ्यो जुष्टमिह बलिहिरासदे देवानां परिशूतमसि परुषवृद्धमसि देवबलिहिर्मा त्वान्वङ्मातिर्यक्पर्वतेराध्यासमाच्छेत्ता ते मारिशं देवबलिः शतवलुषं विरोह सहस्रवलुषाः विवयगुमृहेम पृथिव्याः सम्भृतः पाहि सुसम्भृता त्वा सम्भरां यदित्यैरास्नासीन्द्राण्यै सन्नहनं पूषा ते ग्रन्थिं गृध्नातु सतेमास्थादिन्द्रस्य त्वा बाहुभ्यामुद्यच्छे बृहस्पतेर्मूर्ध्नाहरां निर्वन्तरिक्ष मन्विः देवं गममसि. ओम. शुन्धध्वन्दैव्याय कर्मणे देवयज्ञायै मातरिश्वनो घर्मोऽसि द्यौरसि पृथिव्यसि विश्वधायासि परमेण धाम्ना दृगुंहस्व माह्वार्वसूनां पवित्रमसि शतधारं वसूनां पवित्रमसि सहस्रधारकं हुतस्तोको हुतोद्रप्सोऽग्नये बृहते नाकाय स्वाहाद्या वा पृथिवीभ्यागुंसा विश्वाजिस्सा विश्वव्यजा सा विश्वकर्मा सम्पृच्यध्वमृतावरीरोर्मिणीर्मधुमत्तमा मन्द्राधनस्य सातये सोमे नत्वात नच्मीन्द्राय दधि विष्णो हव्यगुं रक्षस्व. ओम. कर्मणेवान् देवेभ्यः शकेयं वेषायित्वा प्रत्युष्टगुं रक्षः प्रत्युष्टा अरातयो धूरसि धूर्वधूर्वन्तं धूर्व तञ्जोऽस्मान् धूर्वति तन्धूर्वयं वयं धूर्वामस्त्वं देवानामसि सस्नितमं वप्रितमं जुष्टतमं वह्नितमं देवहूतममहृतमसि हविर्धानन्द्रगुंहस्व माह्वार्मित्रस्य त्वा चक्षुषा प्रेक्षेमाभिर्मा संविक्था मा त्वा